पितृभ्यः स्वधायेभ्यः स्वधा नमः। पितामहेभ्यः स्वधायेभ्यः स्वधा नमः। प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः। अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम्। ॐ पितरेभ्ये नमः। ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः। पितामहेभ्यः स्वधायेभ्यः स्वधा नमः। प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः। अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम्। ॐ पितरेभ्ये नमः। ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः। पितामहेभ्यः स्वधायेभ्यः स्वधा नमः। प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः। अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम्। ॐ पितरेभ्ये नमः। ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः। पितामहेभ्यः स्वधायेभ्यः स्वधा नमः। प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः। अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम्। ॐ पितरेभ्ये नमः। ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः। पितामहेभ्यः स्वधायेभ्यः स्वधा नमः। प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः। अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम्। ॐ पितरेभ्ये नमः। ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः। पितामहेभ्यः स्वधायेभ्यः स्वधा नमः। प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः। अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम्। ॐ पितरेभ्ये नमः। ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः। पितामहेभ्यः स्वधायेभ्यः स्वधा नमः। प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः। अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम्। ॐ पितरेभ्ये नमः। ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः। पितामहेभ्यः स्वधायेभ्यः स्वधा नमः। प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः। अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम्। ॐ पितरेभ्ये नमः। ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः। पितामहेभ्यः स्वधायेभ्यः स्वधा नमः। प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः। अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम्। ॐ पितरेभ्ये नमः। ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः। पितामहेभ्यः स्वधायेभ्यः स्वधा नमः। प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः। अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम्। ॐ पितरेभ्ये नमः। ॐ
पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः। ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः। ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः। ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः। ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः। ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः। ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः। ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः। ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः। ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः। ॐ
पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः। ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः। ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः। ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः। ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः। ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः। ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः। ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः। ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः। ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः। ॐ
ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः ॐ पितृभ्यः
पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः ॐ
पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः। ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः। ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः। ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः। ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः। ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः। ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः। ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः। ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः। ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः। ॐ
पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः ॐ
पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः ॐ
पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः। ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः। ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः। ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः। ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः। ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः। ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः। ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः। ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः। ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः। ॐ
पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः। ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः। ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः। ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः। ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः। ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः। ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः। ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः। ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः। ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः। ॐ पितृभ्यः स्वधायेभ्यः
स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः ॐ पितृभ्यः स्वधायेभ्यः स्वधा नमः पितामहेभ्यः स्वधायेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायेभ्यः स्वधा नमः अक्षन्न पितरो मिदनन्तः पितरोति तृपन्तः पितरः शुधन्वम् ॐ पितरेभ्ये नमः।